गतकक्षायां वयं यत् यत् पठितवन्तः एकवारं पुनस्मरणं कुर्मः। भवन्तः वाक्यानि अपि वदन्तु। यथा एकम् उदाहरणं ददामि। अ, आसीत् आसीत् यथा अस्माकं प्रधानमन्त्री यथा मनमोहन सिंह पूर्वप्रधानमन्त्री आसीत् वा प्रधानमन्त्री आसीत्। अस्तु। एवं आसीत् यजित्वा वाक्यानि वदन्ति वा? यथा फलं पुष्पम् आसीत्, युवकः शिशुः आसीत्। एवं कः कः आसीत् वा का आसीत्? वाक्यानि वदन्ति वा? वदन्तु। पुष्पं कलिका आसीत्। उत्तमम्। वृक्षः बीजम् आसीत्। सुन्दरम्। फलं पूर्वं पुष्पम् आसीत्। फलं पूर्वं पुष्पम् आसीत्। उत्तमम्। वदन्तु। मम पूर्वं शिशुः आसीत्। न मम न, मम नाम अहम् मम। अहम् अहं पूर्वं शिशुः आसम्। आसम्। हम्म। इदानीम् आसीत् द्वारा वाक्यानि। पर्जन्यपूर्वं पाम्मि वदतु। मेघम् पर्जन्यं पूर्वं मेघः आसीत्। उत्तमम्। वाक्यानि वदन्ति वा? इतोपि बहूनि वाक्यानि वदन्ति। नगरः पूर्वं ग्रामम् आसीत्। नगरं पूर्वं ग्रामः आसीत्। उत्तमम्। इतोपि वाक्यानि वदन्ति वा? शिक्षकः पूर्वं छात्रः आसीत्। शिक्षकः पूर्वं छात्रः आसीत्। उत्तमम्। वृद्धः पूर्वं युवकः आसीत्। सुन्दरम्। तण्डुलं पूर्वं धानम् आसीत्। धान्यम् आसीत्। इतोपि भास्वती न वदति। वदतु वाक्यम्। विद्या पूर्वम् आसीत्। पम्मी भवत्याः अन्तर्जाले पुनः समस्या भवति, सम्यक् न श्रूयते इति। लक्ष्मण पूर्वं रामो नाम आसीत्। किं? लक्ष्मणः पूर्वं राम नाम आसीत्। लक्ष्मणस्य पूर्वनाम राम आसीत्। মানে লক্ষ্মণের আগে রাম নামটা আছে তো এটাই বলতে চাইলাম। आसे माने आगच्छति আর आसीत् মানে ছিল। আচ্ছা আচ্ছা। যেমন पूर्व प्रधानमंत्री कः आसीत्? मनमोहन सिंह आसीत्। पूर्व मुख्यमंत्री कः आसीत्? बुद्धदेव भट्टाचार्यः आसीत्। एवं आसीत् द्वारा वाक्यम्। आसीत्। बुद्धदेव पूर्वं राजकुमारः आसीत्। बुद्धदेवः पूर्वं राजकुमारः आसीत्। उत्तमम्। गौतम बुद्धः। उत्तमम्। वृष्टिः पूर्वं मेघः आसीत्। वृष्टिः पूर्वं मेघः आसीत्। सुन्दरम्। कालिदासः पूर्वं मूर्खः आसीत्। सुन्दरम्। उत्तमम्। इतोपि वाक्यानि वदन्तु। अद्य कः वासरः? अद्य शुक्रवासरः। अद्य शुक्रवासरः। ह्यः गुरुवासरः आसीत्। गुरुवासरः आसीत्। उत्तमम्। वाक्यानि वदन्तु। युवती पूर्वं शिशुः आसीत्। उत्तमम्। जननी पूर्वं पुत्री आसीत्। जननी पूर्वं पुत्री आसीत्। जननी पूर्वं पुत्री आसीत्। उत्तमम्। इतोपि तर्हि आसीत् द्वारा भवन्तः वाक्यानि वक्तुं शक्नुवन्ति। इदानीम् आसीत्, आसम्,
अहम् आसम्, अहं शिशुः आसम्, अहं चञ्चलः आसम्, भवत्याः के वा काः आसन्, वदन्तु वाक्यानि। अहं विद्यालयस्य छात्रा आसम्। अहं विद्यालयस्य छात्रा आसम्। उत्तमम्। अहम् अहं आसम्। पूर्वं शिशुः आसन्। अहं पूर्वं शिशुः आसम्। उत्तमम्। अहं पाचिका आसम्। अहं किम्? पाचिका। ओ, अहं पूर्वं पाचिका आसम्। पूर्वं बोलते হবে? पूर्वं वदति चेत् न वदति चेदपि अर्थः अवगम्यते। हम्म, अहं पूर्वं नर्तकी आसम्। सुन्दरम्। वदन्तु इतोपि वाक्यानि वदन्तु। अहं पूर्वं चित्रकार आसम्। अहं पूर्वं चित्रकारः आसम्। चित्रकारः न चित्रकारी वा चित्रकरी एवं भवितुमर्हति। हम्म, अहं पूर्वं सरला आसम्। अहं पूर्वं सरला आसम्। उत्तमम्। अहम् अस्मि, अहं युवकः अस्मि, अहं पूर्वं शिशुः आसम्। अहम् अधुना सम्प्रति अहम् वाराणस्याम् अस्मि, अहं पूर्वं पश्चिमबङ्गे आसम्। अहं पूर्वं विश्वविद्यालये आसम्। अहं पूर्वं विश्वविद्यालये आसम्। अहं सम्प्रति गृहे अस्मि, इत्युक्ते प्रकोष्ठे अस्मि। अस्मि आसम् भूतकाले। इतोपि अहम् अधुना अ, गृहे अस्मि। अ, मध्याह्ने अहं चिकित्सालये आसम्। उत्तमम्। अहं पूर्वं कोलिकाता आसम्। अधुना गृहे अस्मि। कलिकातायाम् आसम्। सम्यक्। इतोपि भास्वती भास्वती न वदति। मातुरालये आसम्। अहं पूर्वं मातुलालये आसम्। साधु। सुन्दरम्। স্যার আমার একটু কথা বলতে অসুবিধা হচ্ছে দাঁতে ইয়ে মানে দাঁতে দাঁত তুলেছি তো সেই अस्तु প্রবলেম। अस्तु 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 भवतु भवतु। इतोपि तर्हि आसीत्, आसम्, आसीः। त्वं विद्यालयस्य छात्रा आसीः, त्वं शिशुः आसीः। पम्मी त्वं कलिकातायाम् आसीः, सुमना त्वं मातुलालये आसीः। आसीः, त्वम् आसीः। यथा सुमना मातुलालये आसीः। अहं पश्चिमबङ्गे आसम्। अहं कुत्र आसम्? अहं पश्चिमबङ्गे आसम्। न। त्वं पश्चिमबङ्गे असीः। आम्, त्वं पश्चिमबङ्गे आसीः। अहं शिशुः आसम्। अहं कः आसम्? त्वं त्वं शिशुः शिशुः आसीः। त्वं शिशुः आसीः। अहं चञ्चलः आसम्। तं त्वं चञ्चल चञ्चलः असीः। अहं विद्यालयस्य छात्रः आसम्। त्वं त्वं विद्यालयस्य विद्यालयस्य छात्रा असीः। छात्रा आसीत्। छात्रः आसीः। स्पष्टं? त्वम् आसीः। हा, उत्तमम्। इदानीं पश्यन्तु, आसीत्
बालकः शिशुः आसीत्, वृद्धः युवकः आसीत्, फलं पुष्पम् आसीत्, पुष्पं कलिका आसीत्, वृक्षः बीजम् आसीत्, हम्म? आसीत्। अधुना द्विवचने आस्ताम्, बालको युवकौ किं न बालौ आस्ताम्, महिले बालिके आस्ताम्, किम् अध्यापकौ छात्रौ आस्ताम्, अध्यापिके छात्रे आस्ताम्। एवं द्विवचने वाक्यानि वदन्ति वा? आबां छात्रे आस्ताम्। न, आवां भिन्नमस्ति। आवाम् उत्तमपुरुषे अस्ति, अहम् अस्मि, आवाम् आस्व, आस्व, वयं हा, वयम् आस्म, वयम् आस्म। अच्छा। हा। रूपाणि स्मरन्ति वा? एकवारं रूपाणि वदामि। आसीत्, आस्तम्, आसन्, आसीः, आस्तम्, आस्त, आसम्, आस्व, आस्म। किं रूपाणि कः स्मरति, का स्मरति? सम्पूर्णरूपाणि। हा, धीति वदतु। आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसम् आस्व आस्मः उत्तमं, पाम्मि वदतु। आसीत् आस्त्याम् आसन् असीः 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 आस्त्यम् आस्त आसम् आस्व्य आस्म्य हा, आस्ताम्, आस्व, आस्म। उत्तमं, सर्वे एतत् कण्ठस्थं कुर्वन्तु। हा, सुमने वदतु। आसीत् आस्ताम् आसन् आसी आस्थम् आस्थ आसम् आस्वः आस्मः। हा, आस्मः, आस्वः न, आस्व, आस्म इत्युक्ते विसर्गः नास्ति। अस्तु। मेघदीपे। आसीत् आस्तम् आसन आसीः आस्तम् आस्त आसम् आश्व आश्म हा, प्रथम पुरुषे बहुवचने किम् अस्ति? आसन आसन न, आसन्। आसन उत्तम, आनन्दिते। आसीत् आस्तम् आसन् आसीः आस्तम् आस्त आसम् आस्प आस्म। आसम्, आस्व, आस्म। उत्तमम्। इदानीं पश्यन्तु, एकवचने, द्विवचने, बहुवचने वाक्यानि वदामः। एकवचने उक्तवन्तः, द्विवचने यथा आस्तम्, आस्ताम्, युवकौ बालकौ आस्ताम्, शिक्षकौ छात्रौ आस्ताम्, शिक्षिके छात्रे आस्ताम्, अध्यापकौ छात्रौ आस्ताम्। एवं कौ कौ आस्ताम् वदन्ति वा? वृक्षौ पूर्वम् अङ्कुरौ आस्ताम् हाँ, वृक्षौ पूर्वम् अंकुरौ आस्ताम्, द्विवचने केवलम्। धनिकौ पूर्वं दरिद्रौ आस्ताम् उत्तमम्, धनिकौ पूर्वं दरिद्रौ आस्ताम्। साधु। पुष्पे पूर्वं कलिके आस्ताम्। पुष्पे पूर्वं कलिके आस्ताम्। उत्तमम्। युवकौ पूर्वं बालौ आस्तम्। उत्तमम्। इदानीं बहुवचने आसन् वाक्यानि वदन्ति वा? शिक्षकाः छात्राः आसन्, युवकाः बालकाः आसन्, बालकाः शिशवः आसन्। वदन्ति वा? आसन्। वृक्षे फलानि आसन्, वृक्षे फलानि पूर्वं पुष्पाणि आसन्। आसन् बहुवचने।
वाक्यानि वदन्ति वा? भिक्षे पर्णानि आसन्। पाचिकाः पूर्वं गायिकाः आसन्। वाचिकाः पूर्वं गायिकाः आसन्। अस्तु। बहुवचने जन सूक्ष्मपत्राणि पूर्वं हरितपत्राणि आसन्। शुक्लपर्णानि पूर्वं हरितपर्णानि आसन्। उत्तमम्। इतोपि जनन्यः पूर्वं कन्याः आसन्। काः आसन्? कन्याः कन्याः आसन्। साधु। पुष्पाणि पूर्वे कलि कलिका कलिके आसन्। पुष्पाणि पूर्वं कलिकाः आसन्। कलिकाः आसन्। रसगोलकाः रसगोलकानि पूर्वं दुग्धम् आसन्। उत्तमम्। उत्तमं साधु। इदानीं पश्यन्तु, प्रथमपुरुषे वाक्यानि वयं वक्तुं शक्नुमः, एकवचने, द्विवचने, बहुवचने। इदानीम् उत्तमपुरुषे आशम्, आवाम्, आवाम्, द्विवचने। यथा मम एकं मित्रमस्ति, तु आवां पूर्वं विद्यालयस्य छात्रौ आस्व। आवां पूर्वं विद्यालयस्य छात्रौ आस्व। एवं तो आवां पूर्वं सरलौ आस्व। एवं द्विवचने वक्तुं शक्नुवन्ति वा वाक्यानि? वदन्तु। आसम्, आस्व। हरि ओम्। चिन्तयामि। चिन्तयतु। आस्व यथा आवाम् आस्व, द्विवचने आवाम् आस्व। वयम् आस्म। इदानीम् आवां द्विवचने। आवां छात्रे आस्व। आवां छात्रे आस्व। आवां भगिन्यौ आस्व। आवां भगिन्यौ आस्व। एवं चिन्तयतु, धिति अस्ति, अहमस्मि, आवाम्। अस्तु। तो आवां शिशु आस्व। सम्यक्। आवां आवाम् आवां के वदतु। आवां आवां के? अहं तम्। अस्तु। अहं त्वं वदतु। आवां आवां मित्रे आस्व। उत्तमम्। आवां मित्रे आस्व। उत्तमम्। इदानीम् आवां शत्रु आस्व। किम्? आवाम् अपरिचितौ आस्व। आवाम् अपरिचितौ आस्व। उत्तमम्। आवां चिकित्सकौ आस्व। आवां चिकित्सकौ आस्व। आवां चिकित्सकौ। अस्तु, भवतु। आवाम् आरक्षकौ आस्व। आवाम् आरक्षकौ, आरक्षका, आरक्षके आस्व। अहं मेघद्वीपे च अहं मेघद्वीपे आवां चित्रकारी आस्व। चित्रकरी, चित्रकर्यौ चित्रकर्यौ आस्व। आस्व।
आबाम पाचिके आस्व हाँ, आवाम पाचिके आस्व। बहुवचने वयम, वयम शिशवः। वयं हाँ, वदन्तु। वयं छात्राः आस्म। वयं छात्रः आस्म। अधुना अपि छात्रः स्मः। हम्म। वयं नर्तक आ- वयं नर्तक्यः आस्म। वयं पूर्वं वानराः आस्म। हम्म। इतोपि वयं पूर्वमेव आस्म। किं न स्पष्टम्? লেজ কি বলে? किं? লেজ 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 লেজকে কি বলে? लेज, पुच्छः। হ্যাঁ আচ্ছা বয়ম পূর্বম পুচ্ছা আস্ম। আমরা পূর্বে লেজ ছিলাম। पुच्छधारी আমাদের লেজ ছিল। पुच्छधारी আমরা সবাই লেজ ছিলাম নাকি? সকলের পিছনে কাদের পিছনে লেজ ছিলাম আমরা? আমরা বয়ম পূর্বম না পুচ্ছধারিণः आस्म। वयं पूर्वं पुच्छधारिणः आस्म। वयं वयं पूर्वं वयं पूर्वं विद्यालयस्य छात्राः आस्म। आस्म। तो हाँ, वृक्षाः पूर्वं बीजानि अंकुराः आस्म। बीजानि अंकुराः आस्म। अंकुराः। आस्म। अंकुराः किमर्थम् आस्म? आसन्। आसन् आसन्। वयम् आस्म। वयम्। अरे, हम्म। अंकुराः आसन्। वृक्षाः पूर्वं बीजानि आस्म न आसन्? आसन्। आसन्। तो यत् क्रियापदम् अस्ति, अस् धातु अस्ति। आसीत्, आस्ताम्, आसन्। आसीः, आस्तम्, आस्त। आसम्, आस्व, आस्म। यथा परस्परं प्रश्नः। पम्मि त्वं कः, का आसीः? अहं बालिका आसम्। आसम्, उत्तमम्। सुमने त्वं पूर्वं कुत्र आसीः? अहं पूर्वं मातुरालये आसन्। आसम्, म आसम्। धिति त्वं पूर्वं का आसीः? अहं पूर्वं विद्यालयस्य छात्रा आसम्। उत्तमम्। ब्रतति त्वं पूर्वं का आसीः? अहं पूर्वं बालिकाः आसम्। आसम्। मेघदीपे त्वं पूर्वं कुत्र आसीः? अहं पूर्वं गृहे आसम्। आसम्, उत्तमम्। आनन्दिते त्वं पूर्वं कुत्र आसीः? अहं पूर्वं मातुरालये आसम्। आसम्। इदानीं पाम्मि सुमने परस्परं प्रश्नः। तं पूर्वं कुत्र आसि? आसीः। तं पूर्वं कुत्र आसीः? अहं पूर्वं
विद्यालयस्य छात्रा असि असि না, সুমনা বলল যে তম পূর্বম কুত্র আসিহি, কোথায় ছিলে? अहं पूर्वं कलिकताया आसीः कलिकातायाम आसिहि ना, आसम, अहम आसम। प्रश्नः। त्वं पूर्वं का आसीः अहं पूर्वं बालिका आसम्। अनिन्दिते मेघदीपे परस्परं प्रश्नः। मेघदीपे त्वं पूर्वं का आसीः? अहं पूर्वं गृहे आसम् का आसीः? कुत्र न वदामि, का वदामि, का आसीः? सम्यक्। वदतु मेघदीपा, अहं पूर्वं शिशुः आसम्। अहं पूर्वं शिशुः आसम् प्रश्नः। त्वं पूर्वं का आसीः अहं पूर्वं बालिका आसम्। उत्तमं। व्रतति धिति। त्वां पूर्वं का आसीः अहं पूर्वं बालिकाः आसम्। त्वं पूर्वं कुत्र असि? अहं पूर्वं कलिकातायाम् आसम् उत्तम। एवं ব্যবহারं कर्तुं शक्नुमः। যখন আমাদের অনেকদিন পরে কোনো বন্ধুদের সাথে দেখা হয়, তখন আমরা একটা কথা বলি, "এতদিন কোথায় ছিলিস?" বলি কি না? হ্যাঁ, হ্যাঁ তো সেখানে আমরা এটা ব্যবহার করতে পারি না? "ত্বম কুত্র আসিহি?" "ত্বম কুত্র আসিহি?" তো সেক্ষেত্রে আমরা এটা প্রয়োগ করতে পারি। ত্বম কুত্র আসিহি? বা এর পরিবর্তে আমাদের যদি আসি বলতে সমস্যা হয়, "ভবান কুত্র আসিত?" "ভবতি কুত্র আসিত?" এটাও আমরা বলতে পারি। ঠিক আছে? তো এটা আমাদের অভ্যাস আরো করতে হবে। তোমরা নিজেরা করবে। বাক্য যখন বলবে তখন আরো বলতে পারবে। তো এটা মনে রাখবে, আসিত, আসতাম, আসন, আসিহি, আস্তম, আস্ত, আসম, আসওয়া, আসমা। আজকে দুটো বিষয় বলবো, যেই দুটো বিষয় অলরেডি আমরা পড়ে ফেলেছি। ঠিক আছে? তবু আরেকবার বলে দিচ্ছি। উম लङ् लकारः, क्रियापदस्य लङ् लकारः। वयं सर्वे जानीमः खलु? इदानीं लङ् लकारं पठामः। यथा अपठत्, पठति, अपठत्। यथा गुरुः पुस्तकम् अपठत्। जननी मन्दिरम् अगच्छत्। जननी मन्दिरम् अगच्छत्। जनकः कार्यालयम् अगच्छत्। छात्रः विद्यालयम् अगच्छत्। बानरः फलम् अखादत्। बानरः फलम् अखादत्। तो कः किम् अकरोत्? वाक्यानि वदन्ति वा? कः किम् अकरोत्? अहं संस्कृतम् अपठम्। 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 अस्तु, अहमेकं सन्दर्भं ददामि। अलिखत्। वाल्मीकिः रामायणम् अलिखत्। व्यासः महाभारतम् अलिखत्। कः किं किम् अलिखत्? कालिदासः अभिज्ञानशाकुन्तलम् अलिखत्। उत्तमम्। वाक्यानि वदन्ति वा? जयदेवः गीतगोविन्दम् अलिखत् सुन्दरम्। माघः शिशुपालवधः अलिखत् माघः शिशुपालवधम् अलिखत्। उत्तमम्। मम्मी? भारतिः किरातार्जुनीयम् अलिखत्। उत्तमम्। भाष्यः स्वप्नवासवदत्तम् अलिखत्
उत्तमम्। पतंजलि महाभाष्यम अलिखत। सुन्दरम्। बाणभट्टः चरितम् अलिखत्। उत्तमम्। पाणिनि व्याकरणम अलिखत। पाणिनिः व्याकरणम् अलिखत् व अष्टाध्यायीम् अलिखत्। साधु। तो एवं भूतकाले कः किं किम् अलिखत्, कः किं किम् अपठत्, कः किं किम् अकरोत्। रामः युद्धम् अकरोत्। रामः युद्धम् अकरोत्। कः कः युद्धम् अकरोत्? अर्जुनः युद्धम् अकरोत्। अर्जुनः युद्धम् अकरोत्। दुर्योधनः युद्धम अकरोत्। दुर्योधनः युद्धम् अकरोत्। कर्णः युद्धम् अकरोत्। हम्म, अभिमन्यु युद्धम् अकरोत्। रावणो युद्धम अकरोत्। हम्म, इन्द्रजितः युद्धम् अकरत्। हाँ इंद्रजीतः ना इंद्रजित। इंद्रजित। आरक्ष- हाँ आरक्षकः युद्धम् अकरोत्। आरक्षकः युद्धम् अकरोत्। सैनिकः युद्धम् सैनिकः अकरोत्। उत्तमम्। अद्य जननी गृहे किं किम् अकरोत्? वाक्यानि वदन्ति वा? अद्य जननी गृहे रन्धनम् अकरोत्। उत्तमम्। अद्य जननी गृहे गृहस्वच्छताम् अकरोत्। साधु। अद्य जननी गृहे स्थालिकां प्रक्षालनम् अकरोत्। उत्तमम्। स्थालिकायाः प्रक्षालनम्। अद्य जननी गीतापाठम् अकरत्। उत्तमम्। अद्य जननी गृहे अर्चनम अकरोत्। अर्चनाम् अकरोत्। उत्तमम्। सुन्दरम्। तु पठति अपठत्, लिखति अलिखत्, खादति अखादत्। अखादत्। भवति अभवत्। अभवत्। वदति अवदत्। अवदत्। पतति अपतत्। अपतत्। करोति अकरोत्। अकरत्। अकरोत् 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 चलति अचलत्। अचलत्। अचलत् पश्यति अपश्यत्। अपश्यत्। क्रीडति अक्रीडत्। अक्रीडत्। पिबति अपिबत्। उत्तमम्। तु गच्छति अगच्छत्, पठति अपठत्, लिखति अलिखत्, खादति अखादत्। इदानीम् उत्तमपुरुषे व्यवहारं कुर्मः। अहम् अपठम्। अहं रघुवंशम् अपठम्। भवत्यः किं किम् अपठत् भवत्यः किं किम् अपठन्? अहं अहं मनुसंहिता वदतु। अहं कादम्बरी अपठम्। कादम्बरीम् अपठम्। अहं कादम्बरीम् अपठम्। इतोपि अहम् उत्तररामचरितम् मनुसंहिताम् अपठम्। सुन्दरम्। अहं भागवतम् अपठम्। भागवतम् अपठम्। अहं मनुसंहिता अपठम्। मनुसंहिताम्। अहं पाणिनीयशिक्षाम् अपठम्। अहं पाणिनीयशिक्षाम् अपठम्। उत्तमम्। अहं मुद्राराक्षसम् अपठम्। अहं मुद्राराक्षसम् अपठम्। उत्तमम्। अहं वर्णपरिचय अपठम्। वर्णपरिचयम्। अस्तु। अपठम्।
अपठः मध्यमपुरुषे यथा तं पुस्तकम् अपठः, त्वं पुस्तकम् अपठः, त्वं पुस्तकम् अपठः, अहं पुस्तकम् अपठम्। अहं किम् अपठम्? त्वं पुस्तकम् अपठः। त्वं पुस्तकम् अपठः। अहम् अन्यम् अखादम्। अहं किम् अखादम्? तम् त्वम् अन्यम् अखादः। अखादः। अहम् आ, अहं विश्वविद्यालयम् अगच्छम्। अहं कुत्र अगच्छम्? त्वं विश्वविद्यालयम् अगच्छः। अगच्छः। उत्तमम्। तो एकस्य क्रियापदस्य रूपं सम्यक् वयं पठामः। हम पूर्वम् अवदम् हम पूर्वम् अवदम् एकस्य क्रियापदस्य रूपाणि सम्यक् पठन्तु। यथा अपठत्, अपठताम्, अपठन्, अपठः, अपठतम्, अपठत, अपठम्, अपठाव, अपठाम, अपठम्, अपठाव, अपठाम। अस्तु, सर्वे एकस्य क्रियापदस्य न भवतीनां पार्श्वे यानि क्रियापदानि सन्ति लङ् लकारस्य रूपाणि कण्ठस्थं कुर्वन्तु। एकस्य कण्ठस्थं कुर्वन्ति चेत् बहूनां क्रियापदानां कण्ठस्थः कण्ठस्थः भवति। अस्तु अस्तु, एकः विषयः। द्वितीयः विषयः पठितवान्, लिखितवान्। वाल्मीकिः रामायणं लिखितवान्। कालिदासः अभिज्ञानशाकुन्तलं लिखितवान्। लिखति, लिखितवान्। कः कः किं किं लिखितवान्? माखः शिशुपालवधं लिखितवान्। उत्तमम्। व्यासः महाभारतं कालिदासो उत्तमम्। एवं लिखितवान्, पठति, पठितवान्। खादति, खादितवान्। खादितवान्। गच्छति, गच्छितवान्। न गतवान्। गतवान्। आगच्छति, आगतवान्। उपविशति, उपविशवान्। उपविष्टवान्। उपविशति, उपविष्टवान्। उत्तिष्ठति, उत्तिष्ठितवान् उत्थितवान्। उत्थितवान्। उत्थितवान् उत्तिष्ठति, उत्थितवान्। उत्थितवान्। पठति, पठितवान् पठितवान्। लिखति, लिखितवान् लिखितवान्। खादति, खादितवान्। पश्यति, दृष्टवान् दृष्टवान्। दृष्टवान्। ददाति, दत्तवान्। दत्तवान्। पिबति, पीतवान्। पीतवान् पीतवान्। करोति, कृतवान् पीतवान्। कृतवान्। नयति, नीतवान् नीतवान्। हसति, हसितवान् हसितवान्। आनयति, आनीतवान् आनीतवान्। अनीतवान्। एवं अभ्यासः करणीयः। गच्छति, गतवान्, पठति, पठितवान्। स्त्रीलिङ्गे रूपं किं भवति? गतवती गच्छति, दृष्टवती। दृष्टवती। पठति, पठितवती। लिखति, लिखितवती। खादति। खादितवती। उत्तमम्। इदानीं करोति, कृतवती। पूर्वं वयं पठितवन्तः, सत्यं?
आम् तु आम् भवताम् एकं कार्यमस्ति, एकवारं लङ् लकारे लिखतु। भवती प्रातः आरभ्य किं किम् अकरोत्, अनन्तरं तबतु प्रत्यय संयोज्य लिखतु। भवती प्रातः आरभ्य रात्रिपर्यन्तं किं किं कृतवती, यथा एकम् उदाहरणं ददामि, लङ् लकारे लिखामि। यथा अहं प्रातः उदतिष्ठम्, अहं प्रातः 6 उदतिष्ठम्, अनन्तरं दन्तधावनम् अकरवम्, मुखं प्रक्षालनम् अकरवम्, दन्तधावनम् अकरवम्, मुखप्रक्षालनम् अकरवम्, अनन्तरं स्नानम् अकरवम्, स्वल्पाहारम् अखादम्, पुस्तकम् अपठम्, स्नानम् अकरवम्, पूजाम् अकरवम्, विश्वविद्यालयम् अगच्छम्, पुस्तकम् अपठम्, गृहम् आगच्छम्। एवं रूपेण लङ् लकारं योजयित्वा लिखन्तु। एकं। द्वितीयं किमस्ति न, तबतु प्रत्यय योगेन लेखनीयं। यथा अहं प्रातः 6 उत्थितवान् वा उत्थितवती, स्त्रीलिङ्गे उत्थितवती, अहं पुरुषः अस्मि, उत्थितवान्, दन्तधावनं कृतवान्, मुखप्रक्षालनं कृतवान्, स्नानं कृतवान्, एवं स्नानं कृतवान्, पूजां कृतवान्, विश्वविद्यालयं गतवान्, एवं क्रमशः लिखामः वयं सर्वे। किं सर्वे लिखन्ति वा? आम् महोदय। सर्वे लिखित्वा प्रेषयन्तु, वैयक्तिकं प्रेषयन्तु। अस्तु। किं प्रेषयन्ति? लङ् लकारे आम् पुनश्च तवतु प्रत्यययोगेन प्रातः आरभ्य रात्रिपर्यन्तं किं किम् अकरोत् वा किं किं कृतवती। अस्तु। आम् महोदय। अस्तु। तर्हि अद्य एतावत् पर्यन्तं मम कश्चित् ये अस्ति सभा अस्ति, आन्लैन् माध्यमेन मीटिङ्ग् अस्ति 9 वादनतः, तो अत्रैव त्यजामि। श्वः वयं मेलितुं शक्नुमः। श्वः सायं 8 वादने मेलितुं शक्नुमः वा? न 7 वादने? 7 वादने। तर्हि 8 वादने कलासं अस्ति। अस्तु, कालांशः कलांशः वा सत्रम्। शत्रं हम्म। शत्रं अस्तु तर्हि शत्रं भविष्यति न अस्ति। सत्रम् अस्ति। अस्ति वा सत्रं भविष्यति, उभयमपि शुद्धमस्ति। सत्रम् अस्ति वा सत्रं भविष्यति। आम्। अस्तु तर्हि अद्य एतावत् पर्यन्तं। तर्हि शान्तिमन्त्रम् उच्चारणं करोतु। कापि शान्तिमन्त्रं का उच्चारणं करोति? मेघदीपे करोतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। पुनर्मिलामः श्वः। अस्तु। नमो शुभरात्रि। नमः। शुभरात्रिः। शुभरात्रि सर्वेभ्यः।